सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् हरिः ओम श्री गुरुभ्यो नमः हरिः ओम नमः सर्वेभ्यः इदानीं वयं द्वितीय पाठे भवितुं वाक्यानि पश्यामः तत्र विभक्तिः का वाक्यानि अनुवादनं कुर्मः उमा भगिनी भवती करोति वा अस्तु भगिनि पठतु विनयशीलं छात्रं सर्वे इच्छन्ति विनयशीलं छात्रं छात्रं विशेष्यं विनयशीलं विशेषणं विभक्ति द्वितीया विभक्ति उत्तमम् उद्याने उन्नताः वृक्षाः सन्ति अर्थः किम् everyone likes respectful students उत्तमम् अग्रे पठतु उद्याने उन्नताः वृक्षाः सन्ति उन्नताः वृक्षाः इदानीं वृक्षाः विशेष्यम् उन्नताः विशेषणं विभक्तिः प्रथमा विभक्ति अर्थं वचनं किम् वचनं बहुवचनं पठतु there are tall trees in the garden उत्तमम् शुकाः मधुराणि फलानि खादन्ति parrots eat sweet fruits इदानीं मधुराणि फलानि विशेष्यं फलानि विशेषणं मधुराणि इति विभक्ति द्वितीया विभक्ति बहुवचनं फलानि नपुंसकलिङ्गम् उत्तमम् अग्रे वदतु नार्यः लघुना कन्दुकेन क्रीडन्ति women play with small ball इदानीं लघुना कन्दुकेन विशेष्यं कन्दुकेन विशेषणं लघुना विभक्ति तृतीया विभक्ति एकवचनं तृतीया विभक्ति एकवचनं लघु इति पदं किं शब्दस्य समानमस्ति अत्र लघुना लघुशब्दं गुरुशब्दं समानं गुरुशब्दस्य समानमस्ति गुरुणा इति लघुना उत्तमम् अर्थः का स्माल् स्माल् उत्तमं लघु अनन्तरं फिफ्त् वन् बालिका दीर्घया लेखन्या लिखति गर्ल् रैट्स् वित् लाङ्ग् पेन् दीर्घया लेखन्या विशेष्यं लेखन्या विशेषणं दीर्घया विभक्ति तृतीया विभक्ति उत्तमम् एकवचनं सर्वे नूतनैः पुष्पैः अर्चन्ति everyone offers new flowers नूतनैः पुष्पैः विशेष पुष्पैः अत्र एव्रिवन् ऑफर्स इति भवति चेत् नूतनैः पुष्पैः न भवति ओके तृतीया विभक्ति with everyone performs archanai with new flowers with the new flowers everyone offers with new flowers everyone archanti ityukte
अर्चनं करोति. Everyone performs archanai with new flowers. Okay. Everyone performs archanai with new flowers. नूतनैः पुष्पैः विशेषं पुष्पैः विशेषणं नूतनैः. उत्तमं. विभक्ति तृतीया विभक्ति. अग्रे विभक्ति एव वदतु. विशेषणं विशेष्यं सर्वे जानन्ति. अध्यापकाः उत्तीर्णेभ्यः छात्रेभ्यः प्रशस्तिपत्रं प्रयच्छन्ति. Teachers give away certificates of successful candidates or successful students. Certificates of इति भवति वा? Fourth विभक्ति, चतुर्थी विभक्ति. अधुना ऑफ ओके. ऑफ नास्ति. ऑफ इति भवति चेत् षष्ठी विभक्ति भवति अत्र. अध्यापकाः उत्तीर्णेभ्यः छात्रेभ्यः प्रशस्तिपत्रं प्रयच्छन्ति. ददाति. ददाति. अत्र कः? Teachers give certificates. Certificates to successful. To or for इति भवति. उत्तमम्. अग्रे पठतु. जनाः नद्यां मलिनानि वस्त्राणि क्षालयन्ति. जनाः people wash dirty clothes in the river. उत्तमम्. मलिनानि वस्त्राणि विभक्ति का? द्वितीया विभक्ति अस्ति. उत्तमं. द्वितीया विभक्ति. उत्तमं. बहु सम्यक्. नवमवाक्यं. सर्वे कठिनात् आतपात् ताम्यन्ति. Everyone is tired from extreme heat. From इति भवति. विभक्ति का? extreme heat. पंचमी विभक्ति. पंचमी विभक्ति. उत्तमं. दशमवाक्यम्. उन्नतात् वृक्षात् फलानि पतन्ति. From the tall tree fruits fall. तदपि fruits fall from the tall tree. तदपि विभक्ति. विभक्ति पंचमी विभक्ति. उत्तमं. पंचमी विभक्ति. उत्तमम्. एकादशवाक्यम्. विशाले क्रीडाङ्गणे सर्वे क्रीडन्ति. Everyone is playing in the big playground. विभक्ति सप्तमी विभक्ति. उत्तमं. विशाले क्रीडाङ्गणे. उत्तमम्. उत्तमम्. सर्वेषु स्थलेषु देवः अस्ति. In every place there is God. Every place there is God. सर्व शब्दस्य विभक्ति का? सप्तमी. सप्तमी विभक्ति. सर्वेषु. सर्वेषु. सर्वस्मिन् सर्वयोः सर्वेषु. उत्तमं. त्रयोदशवाक्यं. सकलस्य प्रपञ्चस्य सृष्टिकर्ता परमात्मा. God is the creator of the entire world. Of entire world. उत्तमम्. Of entire. सकलः सकलं सकलः सकलस्य. उत्तमं. प्रपञ्चस्य. उत्तमं. षष्ठी विभक्ति. षष्ठी विभक्ति. अग्रे पठतु. सुदूरात् नगरात् बान्धवाः आगच्छन्ति. Relatives are coming from distant town. नगरात् विभक्ति पंचमी विभक्ति. अत्र लिङ्गं किम्? नपुंसकलिङ्गं. नगरम् इति नपुंसकलिङ्गं. नगरं.
नपुंसकलिङ्गं समानं पुल्लिङ्गपदस्य समानं तृतीया विभक्तितः उत्तमम् उत्तमम् उमा अग्रे पठतु भयङ्करे अरण्ये सिंहः गर्जति lion roars in the dangerous forest अरण्ये विभक्ति सप्तमी विभक्ति वचनम् एकवचनम् अरण्यं नपुंसकलिङ्गम् उत्तमम् अग्रे शिक्षकः चतुरेभ्यः छात्रेभ्यः उपायनं ददाति उपायनं गिफ्ट टीचर गिफ्ट टू क्लेवर स्टूडेंट्स दद्दु भवति तादृशं चतुरेभ्यः छात्रेभ्यः चतुर्थी विभक्ति उत्तमम् अग्रे युद्धे धीराः योद्धाः युध्यन्ते धीराः योद्धाः प्रथमा विभक्ति प्रथमा विभक्ति बहुवचनम् उत्तमम् बहुवचनम् माता उत्तमेन शाकेन पाकं करोति मदर कुक्स विथ गुड वेजिटेबल्स वेजिटेबल्स् अस्ति वा तत्र वेजिटेबल एकवचनम् अत्र विभक्ति तृतीया विभक्ति शाकेन शाकः शाकेन तृतीया विभक्ति वचनम् एकवचनम् लिङ्गमत्र पुल्लिङ्ग शाकः अस्ति वा शाकः शाकं नपुंसकलिङ्गम् अस्ति उत्तमम् शाकं दीर्घा लता वृक्षम् आलम्ब्य वर्धते दीर्घा long climber grows having support of tree holding विभक्ति लता विभक्ति प्रथमा विभक्ति एकवचनम् उत्तमम् महत्यां गुहायां सिंहः वसति lion lives in large cave विभक्ति सप्तमी विभक्ति स्त्रीलिङ्गं गुहायां स्त्रीलिङ्गं एकवचनं स्त्रीलिङ्गम् एकवचनपदमस्ति अत्र विशेषणपदं किं महत्यां मूलशब्दः महत् शब्दः महत् शब्दः नास्ति अत्र महान् महान् इत्युक्ते पुल्लिङ्गपदमस्ति यदि स्त्रीलिङ्गपदम् आगच्छति चेत् महान् महती महती इति भवति किं शब्दस्य समानमस्ति नदी शब्दस्य समानमस्ति महान् महती बुद्धिमान् बुद्धिमती इति भवति उत्तमम् अग्रे पठामः वा पठतु तत्र एकः बालकः क्रीडति one boy plays there एतत् सर्वं वाक्यानि वयं पठितवन्तः किं वाचकशब्दाः विशेषणपदाः
दीर्घाः महती भयङ्करे इति शब्दाः विशेषणपदं विशेषणपदं भेदाः त्रयं वयं दृष्टवन्तः वर्गे के के one more time विशेषणविशेषणपदं त्रिविधाः three types गुणवाचकविशेषणं संख्यावाचकविशेषणं सर्वनामविशेषणं विशेषणं वाक्यानि वयं दृष्टवन्तः माता उत्तमेन शाकेन भयङ्करे अरण्ये कः भेदः गुणवाचकविशेषणं गुणवाचकविशेषणपदम् इदानीं वयं पठामः तत्र एकः बालकः क्रीडति भेदः कः संख्यावाचकविशेषणपदम् उत्तमं तत्र एकः बालकः क्रीडति बालकः इति पदं पुल्लिङ्गपदम् एकपदं बालकः विशेष्यपदं पुल्लिङ्गपदमस्ति एकवचनमेव भवति एकः बालकः वन इति पदं बालकः वर्णयति वन बॉय प्लेस् देयर यदि बालकद्वयं क्रीडति चेत् कथं भवति बालकौ द्वौ बालकौ वदतु अहं न वदामि क्रीडतः तत्र द्वौ बालकौ क्रीडतः इति भवति अग्रे पठतु उमा द्वितीयवाक्यं पठतु एका बालिका विद्यालयं गच्छति एका स्त्रीलिङ्गपदम् एकं फलं नष्टम् अस्ति एकं नपुंसकलिङ्गं त्रयः चोराः मार्गे धावन्ति तृतीयवाक्यस्य अर्थः वदतु एकं फलं नष्टमस्ति one fruit is destroyed उत्तमं त्रयः चोराः मार्गे धावन्ति three thieves run on the road three thieves run on the road उत्तमम् अत्र विभक्तिः का उमा त्रयः चोराः प्रथमविभक्ति त्रयः चोराः उत्तमम् अग्रे पठतु तिस्रः महिलाः विपणिं गतवत्यः three women विपणिं shop विपणिं market three women went to the market three women went to the market यदि महिलाद्वयं गच्छति चेत् गच्छतः चेत् महिले तिस्रः 3 women अस्ति वा उमा 3 women अहं कथं महिले द्वे महिले विपणिं गतवत्यः
अन्त फ्रॉम गतवत्यः गतवत्यौ गतवत्यौ किं शब्दस्य समानं नदी शब्दस्य समानं गतवती गतवत्यौ गतवत्यः नदी नद्यौ नद्यः सभाभवने त्रीणि चित्राणि सन्ति सभाभवने सभाभवनेन सभा என்ன சொல்லுவா gallery museum sabha in the gallery there are 3 pictures त्रीणि चित्राणि नेक्स्ट पठतु अत्र सभाभवने आसन्दाः सन्ति आसन्दाः सन्ति समानसंख्या आसन्दाः सन्ति कथं वदामि இல்ல எனக்கு இது புரியல आसन्दः शब्दः कः पुल्लिङ्गशब्दः अस्ति समानसंख्या कति चित्राणि सन्ति ओके त्रीणि न त्रीणि पुल्लिङ्गपदं त्रीण् विभक्ति का तृतीया विभक्ति त्रीण् तृतीयः वदतु त्रयः प्रथमविभक्ति त्रयः त्रयः आसन्दाः सन्ति अत्र उत्पीठिका अपि सन्ति उत्पीठिका समानसंख्या उत्पीठिका कथं वदति एका उत्पीठिका एका नास्ति समानसंख्या कति चित्राणि सन्ति समानम् आसन्दम् उत्पीठिका सन्ति ओके तिस्रः उत्पीठिकाः सन्ति तिस्रः उत्पीठिकाः सन्ति बहु उत्तमम् उमा अग्रे पठतु विद्यालये 4 अध्यापकाः पाठयन्ति in the 4 teachers teach in the school अध्यापिका चेत् अध्यापिका स्त्रीलिङ्गं चतस्रः अध्यापिकाः पाठयन्ति उत्तमम् अग्रे पठामः वा पठतु उमा अद्य 4 विद्यार्थिन्यः कक्षायां न आगताः today today 4 girls four girl students 4 girl students did not come to the class न आगताः उत्तमम्
चत्वारि फलानि वृक्षात् पतितानि. 4 fruits fall from the tree. द्वौ बालकौ भाषणं कृतवन्तौ. 2 boys gave speech. भाषणम् इत्युक्ते सम्भाषणं, टाक्. Okay. Two boys talked. अவ்வளவுதான் வருமா? Or you can say speech. भाषणं दत्तवन्तः. द्वौ बालकौ दत्तवन्तौ. द्वे बालि. द्वे बालिके गीतं गीतवत्यौ. 2 girls sang the song. गीतवत्यौ. उत्तमम्. मह्यं 2 पत्रे आगते. I received 2 letters. 2 letters. आगतः इति प्रयोगम् अत्र आगता कर्मणि प्रयोगे भवति. समानं कर्तरि एव वक्तुं शक्यते. अग्रिमपाठे वयं पश्यामः. मह्यं तृतीया नास्ति. मह्यं अत्र विभक्ति का उमा? मह्यं मह्यं வந்து தெரியப்பா. एकवचनम् अत्र अहं, द्वितीया मां, द्वितीया मां, तृतीया मया, चतुर्थी मह्यं. चतुर्थी विभक्ति मह्यम्. अस्मद् शब्दस्य चतुर्थी विभक्ति. उत्तमम्. अग्रे वद. एतानि वाक्यानि अपि संख्यावाचकशब्दाः, किन्तु विभक्तिरूपेण भवति. प्रथमा विभक्ति, द्वितीया विभक्ति इति भवति. समानं किं शब्दस्य समानं? कर्मकरः. कर्मकरः उद्याने एकं वृक्षं कर्तितवान्. कर्मकरः the workman, worker. कर्तितवान्, he cut. The worker cut one tree in the garden. Correct? उत्तमम्. एकं वृक्षं द्वितीय विभक्ति. व्याधः एकेन बाणेन पक्षिणं मारितवान्. व्याधः, the hunter. व्याधः पुनः वदतु. व्याधः एकेन बाणेन पक्षिणं मारितवान्. उत्तमं. व्याधः अर्थः किं? hunter. Hunter. Hunter killed the bird with one arrow. एकेन बाणेन तृतीया विभक्ति. उत्तमम्. ग्रामे एकस्मिन् गृहे वेदपाठः प्रचलति. ग्रामे in one house वेदपाठं
प्रचलति one house prachalati means goes on. conductor conduct. So in the village, in one house, Veda Patham was conducted. So ekasmin grihe saptami vibhakti. कार्यक्रमे एकया बालिकया गीतं गीयते. In the program, one song was sung by one girl sang the song. by one girl इति भवति एकया बालिकया तृतीया विभक्ति अत्र कर्मणि प्रयोगे गीयते एका बालिका गीतं गायति एकया बालिकया गीतं गीयते कर्मणि प्रयोगम् अत्र भवति अग्रिमपाठे वयं पश्यामः परन्तु अत्र प्रयोगमेव मुख्यम् एकया बालिकया एकस्यां कपाटिकायां केवलं क्रीडनकानि सन्ति. क्रीडनकानि in one of the cupboards there is only playthings. उत्तमम् एकस्यां कपाटिकायां सप्तमी विभक्ति. प्रधानमन्त्री त्रिभिः जनैः यदि अत्र द्वे कपाटिके सन्ति चेत् सः चेत् द्वे द्वयोः कपाटिकयोः केवलं क्रीडनकानि सन्ति. क्रीडनकानि सन्ति किन्तु भवती रामशब्दम् इति उक्तवती. रामशब्दं नास्ति लताशब्दसमानमस्ति. लतयोः लतासु द्वयोः कपाटिकयोः क्रीडनकानि सन्ति. कपाटिकयोः एकनिमिषं वदतु प्रधानमन्त्री त्रिभिः जनैः सह वार्तालापं कृतवान्. प्रधानमन्त्री प्रैम् मिनिस्टर् त्रिभिः जनैः प्रैम् मिनिस्टर् talks with 3 people. वार्तालापम् इत्युक्ते न्यूस् डिस्कशन् इन्फर्मेशन् डिस्कशन्. अत्र त्रिभिः जनैः विभक्ति का? त्रिभिः जनैः द्वितीया विभक्ति बहुवचनं. तृतीया विभक्ति बहुवचनमस्ति. उत्तमम्. अत्र 4 जनाः सन्ति चेत् 4 चतुर्भिः जनाभिः किमर्थं जनाभिः उमा? जनैः जनैः चतुर्भिः जनैः
अत्र विशेष्यपदस्य बहुवचनं समानमेव जनैः चतुर्भिः जनैः त्रयाणां पुस्तकानां नामानि सः सम्यक् ज्ञातवान् त्रयाणां पुस्तकानि मूणु three नामानि सः सम्यक् he remembers the names of 3 books. ज्ञातवान् इत्युक्ते रिमेम्बर् अर्थः वा ज्ञातवान् रिमेम्बर्ड् ज्ञातम् इत्युक्ते रिमेम्बर् ज्ञातवान् तेरियुं he knows he knew well names of 3 books त्रयाणां पुस्तकानां चत्वारि पुस्तकानि सन्ति चेत् चतुराणां भवति पुस्तकं चतुर्णां पुस्तकानाम् उत्तमम् अग्रे नगरे 3 स्थलेषु कोलाहलः प्रवृत्तः 3 places in the town sorry meaning कोलाहलः noise okay there was noise so there was noise in 3 places in the town त्रिषु स्थलेषु सप्तमी विभक्ति बहुवचने भवति कण्डोले 4 फलानि उत्तमानि सन्ति 4 fruits 4 good fruits 4 good fruits are there in the basket उत्तमम् 4 फलानि கண்டோலே இது வந்து द्वितीया विभक्ति वा चत्वारि फलानि प्रथमा विभक्ति वृक्षे पुष्पाणि सन्ति पुष्पाणि प्रथमा विभक्ति अस्ति अग्रे पठतु दशमवाक्यं चतुरः बालकान् माता आहूतवती मदर calls the 4 children बालकान् द्वितीया विभक्ति चतुरः बालकान् त्रयः बालकाः सन्ति चेत् त्रीन् बालकान् माता आहूतवती बालकद्वयं सः बालकद्वयं द्वाभ्यां
second vibhakti same. Dvau. द्वौ Dvau balakau मातौ उत्तमं द्वौ बालकौ माता आहूतवती अग्रे कार्यक्रमे चतस्रः भगिन्यः सम्यक् कार्यं कृतवत्यः. The four sisters भगिन्यः, four sisters did very good job in the program. उत्तमं चतस्रः भगिन्यः. यदि सहोदराः सन्ति समानसङ्ख्या सहोदराः पुल्लिङ्गं चत्वारः सहोदरः उत्तमं समानसङ्ख्या मित्राणि सन्ति चत्वारि मित्राणि उत्तमं बहु उत्तमं बहु उत्तमम् अग्रे पठतु वने चतुर्श्रुभिः पुनः वदतु वने चतस्रुभिः धेनुभिः सह वत्सः चरति. वत्सः बॉय और सन. वत्सः काफ् अपि आगन्तुं शक्यते. काफ् अपि वत्सः. So 4 cows were grazing with the calves in the forest. चतस्रुभिः धेनुभिः. यदि अत्र गजः चतुर्भिः गजः चतुर्भिः उमा गजेन गजाभ्यां गजैः. पुनः वदतु अधिकतया केते. पुनः वदतु वने चतुर्भिः गजैः सह चरति. वत्सः चरति. अत्र वत्सः इति पदं वचनं कः? तादृशं चरति एव भवति. वत्सः चरति. वत्सः कैः सह चरति? चतस्रुभिः धेनुभिः सह चरति. अत्र प्रथमाविभक्ति एकवचने एव अस्ति. तादृशं चरति इति एकवचने एव. द्वयोः वृक्षयोः
औन्नत्यं पश्य औन्नत्यं न meaning औन्नत्यम् इत्युक्ते height तदेव अहं गृहपाठमिति उक्तवती खलु नूतनशब्दं दृष्ट्वा अर्थं ज्ञातम् अवश्यम् ಅದಕ್ಕೆ ತಾನೇ ನಾನು ಹೋಮ್ವರ್ಕ್ ಕೊಟ್ಟೆ द्वयोः दृश्ययोः वदतु look at the height of the two trees पश्य लकारः कः लोट्लकारः लोट्लकारः उत्तमम् द्वयोः वृक्षयोः षष्ठी विभक्ति उत्तमम् द्वे बालिके विद्यालये स्तम्भे पठतः the two girls study well in the school उत्तमम् so द्वे बालिके प्रथमो विभक्ति द्वौ बालकौ वेगेन धावतः the two boys run fast run fast यदि समानमित्रम् अस्ति चेत् मित्रं मित्रशब्दं प्रयोगं द्वे मित्रे वेगेन धावतः उत्तमं द्वे मित्रे वेगेन धावतः बहु सम्यक् उमा धन्यवादः इदानीं समापयामः अग्रे वयं वाक्यानि पश्यामः धन्यवादः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः पुनः मिलामः धन्यवादः नमो नमः द्वादशी कक्षा संस्कृतम् आह्लादः पाठ्यपुस्तकं नाट्यविशेषः